श्रीगणेशाय नमः। श्रीलक्ष्मीकवचम् विनियोगः। ॐ अस्य श्री लक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता, अनुष्टुप् छन्दः, श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे चाग्रतः पातु, कमला पातु पृष्ठतः, नारायणी शीर्षदेशे, सर्वाङ्गे श्रीस्वरूपिणी, रमापत्नी तु प्रत्यङ्गे, सदावतु क्षमेश्वरी, विशालाक्षी योगमाया, कौमारी चक्रिणी तथा, जयद्दात्री धनदात्री, पाशाक्षमालिनी शुभा, हरिप्रिया हरिरामा, जयङ्करी महोदरी, कृष्णपारायणा देवी, श्रीकृष्ण मनमोहिनी, जयङ्करे महारौद्रे, सिद्धिदात्रे शुभङ्करे, सुखदा मोक्षदा देवी, चित्रकूटनिवासिनी, भयं हरतु भक्तानां, भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः, त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं, भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु, धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र, धनार्थे लभते धनं, मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं, वन्ध्या च गर्भिणी भवेत्, धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत्, मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यति, सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने, राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम्, अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यते। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं, शृणुयाद्य शुद्धबुद्ध्या द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति, सर्वबन्धात् विमुच्यते, मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः, लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्, शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। श्रीर्विष्णुः कमला सारङ्गी, लक्ष्मीर्वैकुण्ठनायकः, पद्मालया चतुर्बाहु, क्षीराब्धे तनयाच्युतः, इन्दिरा पुण्डरीकाक्षा, रमा गरुडवाहनः, भार्गवी शेषपर्यङ्को, विशालाक्षी जनार्दनः, स्वर्णाङ्गी वरदो देवी, हरिरिन्दुमुखी प्रभुः, सुन्दरी नरकध्वंसी, लोकमाता मुरान्तकः, भक्तप्रिया दानवारिः, अम्बिका मधुसूदनः, वैष्णवी देवकी पुत्रो, रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी सौरिः कान्तासुरेश्वरः नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रह रमा मुकुन्दः सुमुखी मुचुकुन्द वरप्रदः वेदवेद्याब्धिजा माता सुरूपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सुवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। नमस्ते श्री शिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते विश्वे रूपे नमस्तुभ्यं। त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। सुमनसवन्दित सुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डित लोकनुते। हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मि रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते। सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषितवासितवाद्यनुते। कनकधरास्तुति वैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे। नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुबिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते। वेदपुराणेतिहाससुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मीरूपेण पालय माम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं। यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र, धनार्थे लभते धनं, मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं, वन्ध्या च गर्भिणी भवेत्, धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद् भवेत्, मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम्, अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं, शृणुयाद्यः शुद्धबुद्ध्या द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते, मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः, लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्, शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। श्रीर्विष्णुः कमला सारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु क्षीराब्धितनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः भार्गवी शेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रिया दानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी सौरिः कान्तासुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः। रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः वेदवेद्याब्धिजामाता सुरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रियास्तोत्रकारः सुकुमारे सुवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हे कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मी सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये। रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते। हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते। जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये। गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते। सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते। जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये। अनुदिनमर्चित कुङ्कुमधूसरभूषितवासितवाद्यनुते। कनकधरास्तुति वैभववन्दित शङ्करदेशिक मान्यपदे। जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये। मणिमय भूषित कर्णविभूषण शान्ति समावृत हास्यमुखे। नवनिधिदायिनि कलिमलहारिणि कामित फलप्रद हस्तयुते। जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुबिनाद सुपूर्णमये। घुम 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 शङ्खनिनाद सुवाद्यनुते। वेद पुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते। जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरे। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरे। कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी। जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां। तथा च रणमध्यतः। पठनात् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्यात् द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। श्रीर्विष्णुः कमला सारङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहु क्षीराब्धे तनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः। भार्गवी शेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखी प्रभुः। सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रिया दानवारिः अम्बिका मधुसूदनः। वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः। नित्या सत्यव्रतो गौरी सौरिः कान्ता सुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः। माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानघः। जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो माया कंसविदारणः। महेश्वरी महादेवो परमा पुण्यविग्रह। रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः। वेदवेद्याब्धिजा माता सुरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः। विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः। यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सुवर्णकः। मानिनी मन्दरधरो सावित्री जन्मवर्जितः। मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः। जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च। यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी। कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणि कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते। हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मीरूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते। सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते। कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणत सुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये। मणिमय भूषित कर्णविभूषण शान्ति समावृत हास्यमुखे। नवनिधिदायिनि कलिमलहारिणि कामित फलप्रद हस्तयुते। जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुबिनाद सुपूर्णमये। घुम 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 शङ्खनिनाद सुवाद्यनुते। वेद पुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते। जय जय हे मधुसूदन कामिनि धनलक्ष्मीरूपेण पालय माम्।